श्रीगुरुभ्यो नमः। अथ नामलिङ्गानुशासनं नाम अमरकोशः। यस्य ज्ञानदया सिन्धोरगाधस्यानघागुणाः सेव्यतामक्षयो धीरा सश्रिये चामृताय च। समाहृत्यान्यतन्त्राणि संक्षिप्तैः प्रतिसंस्कृतैः सम्पूर्णमुच्यते वर्गैर्नामलिङ्गानुशासनम्। प्रायशो रूपभेदेन साहचर्याच्च कुत्रचित् स्त्रीपुंनपुंसकं ज्ञेयं तद्विशेषविधिः क्वचित्। भेदाख्यानाय न द्वन्द्वो नैकशेषो न सङ्करः कृतोऽत्र भिन्नलिङ्गानामनुक्तानां क्रमादृते। त्रिलिङ्ग्यां त्रिष्विति पदं मिथुने तु द्वयोरिति निषिद्धलिङ्गं शेषार्थं त्वन्ताथादिनपूर्वभाक्। स्वरव्ययं स्वर्गनाकत्रिदिवत्त्रिदशालया सुरलोकोद्यो दिवौ द्वे स्त्रियां क्लीबे त्रिविष्टपम्। अमरा निर्जरा देवास्त्रिदशा विबुधास्सुरा सुपर्वाणः सुमनसस्त्रिदिवेशादिवौकसः। आदितेयादिविशदो लेखा अदितिनन्दना आदित्या ऋभवो स्वप्ना अमर्त्या अमृतान्धसः। बहिर्मुखाः क्रतुभुजो गीर्वाणा दानवारयः वृन्दारका दैवतानि पुंसि वा देवता स्त्रियाम्। आदित्यविश्ववसवस्तुषिता भास्वरानिला महाराजिकसाध्याश्च रुद्राश्च गणदेवता। विद्याधराप्सरो यक्ष रक्षो गन्धर्वकिन्नरा पिशाचो गुह्यकः सिद्धो भूतो मी देवयोनयः। असुरा दैत्यदैतेय दनुजेन्द्रारिदानवा शुक्रशिष्यादितिसुताः पूर्वदेवासुरद्विषः। सर्वज्ञः सुगतो बुद्धो धर्मराजस्तथागतः समन्तभद्रो भगवान् मारजिल्लोकजिज्जिनः। षडभिज्ञो दशबलोद्वयवादी विनायकः मुनीन्द्रश्रीघनः शास्ता मुनिः शाक्यमुनिस्तुयः। सशाक्यसिंहः सर्वार्थसिद्धः सः गौतमश्चार्कबन्धुश्च मायादेवीसुतश्च सः। ब्रह्मात्मभूः सुरज्येष्ठः परमेष्ठी पितामहः हिरण्यगर्भो लोकेशः स्वयम्भूश्चतुराननः। धाताब्जयो निर्द्रुहिणो विरिञ्चिः कमलासनः स्रष्टा प्रजापतिर्वेधा विधाता विश्वसृग्विधिः। नाभिजन्माण्डजः पूर्वो निधनः कमलोद्भवः सदानन्दो रजो मूर्तिः सत्यको हंसवाहनः। विष्णुर्नारायणः कृष्णो वैकुण्ठो विष्टरस्रवा दामोदरो हृषीकेशः केशवो माधवस्वभूः। दैत्यारिः पुण्डरीकाक्षो गोविन्दो गरुडध्वजः पीताम्बरोच्युतः शार्ङ्गी विश्वक्सेनो जनार्दनः। उपेन्द्र इन्द्रावरजश्चक्रपाणिश्चतुर्भुजः पद्मनाभो मधुरिपुर्वासुदेवस्त्रिविक्रमः। देवकीनन्दनः शौरिः श्रीपतिः पुरुषोत्तमः वनमाली बलिध्वंसी कंसारातिरधोक्षजः। विश्वम्भरः कैटभजित् विधुश्रीवत्सलाञ्छनः पुराणपुरुषो यज्ञपुरुषो नरकान्तकः। जलशायी विश्वरूपो मुकुन्दो मुरमर्दनः वसुदेवोऽस्य जनकः स एवानकदुन्दुभिः। बलभद्रः प्रलम्बघ्नो बलदेवोच्युताग्रजः रेवतीरमणो रामः कामपालो हलायुधः। नीलाम्बरो रौहिणेयस्तालाङ्को मुसलीहली सङ्कर्षणः सीरपाणिः कालिन्दीभेदनो बलः। मदनो मन्मथो मारः प्रद्युम्नो मीनकेतनः कन्दर्पो दर्पको नङ्गः कामः पञ्चशरस्मरः। शम्बरारिर्मनसिजः कुसुमेषुरनन्यजः पुष्पधन्वारतिपतिर्मकरध्वज आत्मभूः। अरविन्दमशोकञ्च अच्युतञ्च नवमल्लिका नीलोत्पलञ्च पञ्चैते पञ्चबाणस्य सायका उन्मादनस्तापनश्च शोषणस्तम्भनस्तथा सम्मोहनश्च कामस्य पञ्चबाणाः प्रकीर्तिता ब्रह्मसूर्विश्वकेतुः स्यादनिरुद्ध उषापतिः लक्ष्मी पद्मालया पद्मा कमला श्रीर्हरिप्रिया इन्दिरा लोकमाता मा क्षीरोदतनया रमा भार्गवी लोकजननी क्षीरसागरकन्यका शङ्खो लक्ष्मीपतेः पाञ्चजन्यश्चक्रं सुदर्शनं कौमोदकी गदा खड्गो नन्दकः कौस्तुभो मणिः चापस्सार्ङ्गमुरारेस्तु श्रीवत्सो लाञ्छनं स्मृतम् अश्वाशशैव्यसुग्रीवमेघपुष्पबलाहका सारथिर्दारुको मन्त्री ह्युद्धवश्चानुजो गदः गरुत्मान् गरुडस्तार्क्ष्यो वैनतेयः खगेश्वरः नागान्तको विष्णुरथः सुपर्णः पन्नगाशनः शम्भुरीशः पशुपतिः शिवः शूली महेश्वरः ईश्वरः सर्व ईशानः शङ्करश्चन्द्रशेखरः भूतेशः खड्गपरशुर्गिरीशो गिरिशो मृडः मृत्युञ्जयः कृत्तिवासाः पिनाकी प्रमथाधिपः उग्रः कपर्दी श्रीकण्ठः शितिकण्ठः कपालभृत् वामदेवो महादेवो विरूपाक्षस्त्रिलोचनः कृशानुता सर्वज्ञो धूर्जटिर्नीललोहितः हरस्मरहरो भर्गस्त्र्यम्बकस्त्रिपुरान्तकः गङ्गाधरोऽन्धकरिपुः ऋतुध्वंसी वृषध्वजः व्योमकेशो भवो भीमस्थाणुरुद्र उमापतिः अहिर्बुध्न्योष्टमूर्तिश्च गजारिश्च महानटः कपर्दोऽस्य जटाजूटः पिनाको गजवन्धनुः प्रमथास्युः पारिषदा ब्राह्मीत्याद्यास्तु मातरः ब्राह्मी माहेश्वरी चैव कौमारी वैष्णवी तथा वाराही च तथेन्द्राणी चामुण्डा सप्तमातरः विभूतिर्भूतिरैश्वर्यमणिमादिकमष्टधा अणिमा महिमा चैव गरिमा लघिमा तथा प्राप्तिः प्राकाम्यमीशित्वं वशित्वं चाष्टसिद्धयः उमा कात्यायनी गौरी काली हैमवतीश्वरी शिवा भवानी रुद्राणी शर्वाणी सर्वमङ्गला अपर्णा पार्वती दुर्गा मृडानी चण्डिकाम्बिका आर्या दाक्षायणी चैव गिरिजा मेनकात्मजा कर्ममोटी तु चामुण्डा चर्ममुण्डा तु चर्चिका विनायको विघ्नराजद्वैमातुरगणाधिपा अप्येकदन्त हेरम्ब लम्बोदर गजानना कार्तिकेयो महासेनः शरजन्मा षडाननः पार्वतीनन्दनस्कन्दः सेनानीरग्निभूर्गुहः बाहुलेयस्तारकजेद्विशाखशिखिवाहनः षाण्मातुरः कुमारः क्रौञ्चदारणः शृङ्गी भृङ्गी हृदिस्तुण्डी नन्दिको नन्दिकेश्वरः इन्द्रो मरुत्वान् मघवा बिडौजा पाकशासनः वृद्धस्रवाः सुनासीरः पुरुहूतः पुरन्दरः जिष्णुर्लेखर्षभः शक्रः शतमन्युर्दिवस्पतिः सुत्रामा गोत्रभिद्वज्री वासवो वृत्रः वृषा वास्तोष्पतिः सुरपतिर्बलारातिः जम्भभेदी हरिहयस्वाराण्णमुचिसूदनः सङ्क्रन्दनो दुष्यवनस्तुराषाण्मेघवाहनः आखण्डलः सहस्राक्ष ऋभुक्षास्तस्य तु प्रिया पुलोमजा सचीन्द्राणी नगरी त्वमरावती हय उच्चैस्रवासूतो मातलिर्नन्दनं वनं स्यात्प्रासादो वैजयन्तो जयन्तः पाकशासनिः ऐरावतो भ्रमातङ्गै रावणा भ्रमुवल्लभा। ह्रादिनी वज्रमस्त्री स्यात् कुलिशं भिदुरं पविः शतकोटिस्वरुः दम्भोलिरशनिर्द्वयो व्योमयानं विमानोऽस्त्री नारदाद्यासुरर्षयः स्यात् सुधर्मा देवसभा पीयूषममृतं सुधा मन्दाकिनी वियद्गङ्गा स्वर्णदी सुरदीर्घिका मेरुः सुमेरुर्हेमाद्री रत्नसानुसुरालयः पञ्चैते देवतरवो मन्दारः पारिजातकः सन्तानः कल्पवृक्षश्च पुंसिवा हरिचन्दनं सनत्कुमारो वैधात्रस्वर्वैद्यावश्विनीसुतौ नासत्यावश्विनौ दस्रावाश्विनेयौ च तावुभौ स्त्रियां बहुष्वप्सरसस्वर्वेश्या उर्वशीमुखाः घृताची मेनकारम्भा उर्वशी च तिलोत्तमा सुकेशी मञ्जुघोषाद्याः कथ्यन्तेऽप्सरसो बुधैः हाहाहूहूश्चैवमाद्या गन्धर्वास्त्रिदिवौकसाम् अग्निर्वैश्वानरो वह्निर्वीतिहोत्रो धनञ्जयः कृपीटयो निर्ज्वलनो जातवेदास्तनूनपात् बर्हिःशुष्मा कृष्णवर्त्मा शोचिष्केश उषर्बुधः आश्रयाशो बृहद्भानुः कृशानुः पावको नलः रोहिताश्वो वायुसखशिखावानाशुषुक्षणिः हिरण्यरेताहुतभोग्दहनो हव्यवाहनः सप्तार्चिर्दमुनाः शुक्रश्चित्रभानुर्विभावसुः शुचिरपित्तमौर्वस्तु वाडवो वडवानलः वह्नेर्द्वयोर्ज्वालकीलावर्चिर्हेतिशिखास्त्रियां त्रिषु स्फुलिङ्गोऽग्निगणः सन्तापः सञ्ज्वरः समौ उल्कास्यान्निर्गतज्वाला भूतिर्भसितभस्मनी क्षारो रक्षा च दावस्तु दवो वनहुताशनः धर्मराजः पितृपतिः समवर्ती परेतराट् कृतान्तो यमुनाभ्राता शमनो यमराड्यमः कालो दण्डधरश्राद्धदेवो वैवस्वतोऽन्तकः राक्षसः कौणपः क्रव्यात् क्रव्यादो सर्प आशरः रात्रिञ्चरो रात्रिचरः कर्बुरो निकषात्मजः यातुधानः पुण्यजनो निर्वृतो यातु रक्षसि प्रचेता वरुणः पाशी यादसां पतिरपतिः श्वसनस्पर्शनो वायुर्मातरिश्वा सदा गतिः पृषदश्वो गन्धवहो गन्धवाहानिलाशुगा समीरमारुतमरो जगत्प्राणसमीरणा नभस्वद्वातपवन पवमानप्रभञ्जना प्रकम्पनो महावातो झञ्झावातसवृष्टिकः प्राणोपानः समानश्चोदानव्यानौ च वायवः हृदि प्राणो गुदे पानः समानो नाभिमण्डले उदानः कण्ठदेशे स्याद्व्यानः सर्वशरीरगः शरीरस्था इमे रंहस्तरसीतुरयस्यदः जवोऽथ शीघ्रं त्वरितं लघुक्षिप्रमरन्द्रुतं सत्वरञ्च फलन्तूर्णमविलम्बितमाशु च सतता नारताश्रान्तसन्तता विरतानिशं नित्यानवरताजस्रमप्यथातिशयो भरः अतिवेलभृशात्यर्थातिमात्रोद्गाढनिर्भरं तीव्रैकान्तनितान्तानि गाढबाढदृढानि च क्लीबे शीघ्राद्यसत्त्वेष्यात्रिष्वेषां सत्त्वगामि यत् कुबेरस्त्र्यम्बकसखो यक्षराड्गुह्यकेश्वरः मनुष्यधर्माधनदो राजराजो धनाधिपः किन्नरेशो वैश्रमणः पौलस्त्यो नरवाहनः यक्षैकपिङ्गैलविलश्रीदपुण्यजनेश्वरा अस्योद्यानं चैत्ररथं पुत्रस्तु नलकूबरः कैलासस्थानमलका पूर्विमानन्तु पुष्पकं स्यात् किन्नरः किं पुरुषस्तुरङ्गवदनो मयुः निधिर्नाशे वधिर्भेदाः पद्मशङ्खादयो निधे महापद्मश्च पद्मश्च शङ्खो मकरकच्छपौ मुकुन्दकुन्दनीलाश्च खर्वश्च निधयो नव।